Hare Krishna, everyone. Today we will be learning Bhagavatam, important verses. We are in the third canto. Today we will start chanting important verses from chapter 15 of third canto. Let us start with the 25th shloka from 15th chapter of third canto. Repeat after me. ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय। Chapter 15 is about description of the kingdom of God. Yat cha यच्च bhajanti व्रजन्ति animisham अनिमिषाम् rishabha ऋषभ anuvritya अनुवृत्त्या दूरे दूरे yamaha यमाः hi upari हि उपरि naha नः गृहणीय गृहाणीया शीलाः शीलाः भर्तुः भर्तुः मिथः मिथः सुयशसः सुयशः कथन कथन अनुराग अनुराग वैक्लव्य वैक्लव्य बाष्पकलया बाष्पकलया it is बाष्पकलया बाष्पकलया पुलकीकृत पुलकीकृत अंगाः अंगाः line by line यच्च व्रजन्त्यनिमाशं वृषभानुवृत्त्या वृत्त्याः नहीं वृत्त्यावन यच्च भानुवृत्त्या और एक बार यच्च व्रजन्त्यनिमाशं ऋषभानुवृत्त्या ऋषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहानीय शीलाः दूरे यमायुपरि शीलाः और एक बार दूरे यमाह्युपरि न स्पृहणीय शीलाः दूरे यमायुपरि न स्पृहणीयः शीलाः भर्तुर्मिथ सुयशस कथनानुराग भर्तुर्मिथ सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृतांगाः वैक्लव्य बाष्पकलया पुलकीकृतांगाः दो लाइन यच्च
व्रजन्त्यनिमाश अनिमिषाश एक मिनट। यच्च व्रजन्त्यनिमिषाम् वृषभानुवृत्त्या दूरे यमा ह्युपरि न स्पृहणीयशीलाः। Repeat. I will repeat both the lines once more, since I also made a few mistakes initially. यच्च व्रजन्त्यनिमिषां ऋषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः। Next two lines. भर्तुर्मिथ सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृतांगाः। One more time, दोनों लाइन। भर्तुर्मिथ सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृतांगाः। पूरा श्लोक। यच्च व्रजन्त्यनिमिषां ऋषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः। भर्तुमित सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृतांगाः। थोड़ा सा टफ श्लोक है, और एक बार रिपीट करेंगे पूरा श्लोक। यच्च व्रजन्त्यनिमिषां ऋषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः। भर्तुमिथ सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृतांगाः। Translation. Persons whose bodily features change in ecstasy and who breathe heavily
and perspire due to the hearing the glories of the Lord, are promoted to the kingdom of God, even though they do not care for meditation and other austerities. The kingdom of God is above the material universes, and it is desired by Brahma and other demigods. Line by line, tune में सीखेंगे. यच्छ व्रजन्त्यनिमिषां वृषभानुवृत्त्या यच्छ व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः दूरे यमाह्युपरि स्पृहणीयशीलाः दूरे यमाह्युपरि न स्पृहणीयशीलाः दूरे यमाह्युपरि न स्पृहणीयशीलाः वर्तुमिथ सुयशस कथानानुराग भर्तुमिथ सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृताङ्गाः वैक्लव्य बाष्पकलया पुलकीकृताङ्गाः दो लाइन. यच्च व्रजन्त्यनिमिषां ऋषभानुवृत्त्या दूरे यमाह्युपरि न स्फुरणीयशीलाः यच्च व्रजन्त्यनिमिषां ऋषभानुवृत्त्या दूरे यमाह्युपरि नः स्पृहणीयशीलाः यच्च व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः यच्च व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः अर्तुर्मित सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृताङ्गाः सुयशः कथनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः वर्तुमित सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृताङ्गाः पूरा श्लोक. यच्च व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः भर्तुमितः सुयशस कथनानुराग वैक्लव्य बाष्पकलया पुलकीकृताङ्गाः
यच्चभजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमाह्युपरि न श्वहयशीलः भर्तुं मृत्युषु यश कथानुराग वैक्लव्य बाष्पकलया पुलकीकृतांगाः। और एक बार, यच्छव्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमायुपरि न स्पृहणीयशीलाः भर्तुमितस्सु यशस कथनानुराग वैक्लव्यबाष्पकलया पुलकीकृतांगाः। वृषभानुवृत्त्या दूरे यमाह्युपरिणशीलाः वैक्लव्य बाष्पकलया पुलकीकृतांगाः। Next important verse 3.15.43. Tasya Aravind Nayanasya Pada Aravind Kinjalka Mishra Tulasi Makaranda Vayuhu Antahagataha Swavivarena Chakara Tesham Sankshobham Akshara Jusham Api Chitta Tanvoho Tasyaravinda Nayanasya Padaravinda Kinjalka Mishra Tulasi Makaranda Vayuhu Antargata Swavivarena Chakara Tesham Sankshobham Aksharajusham Api Chitta Tanvoho Last line और एक बार Sankshobham Aksharajusham Api Chitta Tanvoho दो लाइन तस्यारविंद नयनस्य पदारविंद किंजल्क मिश्र तुलसी मकरंद वायुः अंतर्गत स्वविवरेण चकार तेषां संक्षोभम अक्षरजुषाम अपि चित्त तन्वोः
अंतर्गतस्वविवरेण चकारते अपि चित्ततन्वोः तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्र तुलसी मकरन्द वायुः अंतर्गत स्वविवरेण चकार तेषां संक्षोभम् अक्षरजुषाम् अपि चित्ततन्वोः तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गतस्वविवरेण सोमम् अक्षरजुषामपि चित्ततन्वोः. Translation. When the breeze carrying the aroma of tulasi leaves from the toes of the lotus feet of personality of Godhead entered the nostrils of those sages, they experienced a change both in body and in mind, even though they were attached to the impersonal Brahman understanding. Line by line, tune music. तस्यारविन्दनयनस्य पदारविन्द तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्र तुलसी मकरन्द वायुः किञ्जल्कमिश्र तुलसी मकरन्द वायुः अंतर्गत स्वविवरेण चकार तेषाम् अंतर्गत स्वविवरेण चकार तेषाम् संक्षोभमक्षरजुषाम् अपि चित्ततन्वोः संक्षोभमक्षरजुषामपि चित्ततन्वोः दो लाइन तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्र तुलसी मकरन्द वायुः तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्र तुलसी मकरन्द वायुः अंतर्गत स्वविवरेण चकार तेषाम् संक्षोभमक्षरजुषामपि चित्ततन्वोः चित्ततन्वोः
अन्तर्गतस्वविवरेण चकार तेषां संक्षोभमक्षरजुषामपि चित्ततन्वोः अन्तर्गतः स्वविवरेण चकारते संक्षोभमकरन् सरचामपि चित्ततन्वोः। श्लोक तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गतस्वविवरेण चकार तेषां संक्षोभमक्षरजुषामपि चित्ततन्वोः तस्यारविन्दनस्नयनस्यारविन्द कुञ्जकल्मिषतुलसी मकरन्द अन्तर्गतः स्वविवरेण चकारतेषां संक्षोभमक्षरमपि चित्ततन्वोः। और एक बार तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गतस्वविवरेण चकार तेषां संक्षोभमक्षरजुषामपि चित्ततन्वोः अरविन्दनयनस्य अरविन्द तुलसीमकरन्द आयुः अन्तर्गतः स्वविवरेण चकारतेषां संक्षोभमक्षरजुषामपि चित्ततन्वोः। Next shloka is from 23rd chapter, Devahuti's Lamentation, 3.23.56. Na iha yat karma dharmaya na viragaya कल्पते न तीर्थपद सेवायै जीवन अपि मृतः हि सः नेह यत् कर्म धर्माय न विरागाय कल्पते न तीर्थपद सेवायै जीवन्नपि मृतो हि सः नेह यत् कर्म धर्माय न विरागाय कल्पते न तीर्थपद सेवायै जीवन्नपि मृतो हि सः पूरा श्लोक नेह यत् कर्म धर्माय न विरागाय कल्पते न तीर्थपद सेवायै जीवन्नपि मृतो हि सः कर्म धर्माय न विरागाय कल्पते पद सेवायै जीवन्नपि मृतो हि सः। Translation: anyone whose work is not meant to elevate him to religious life
Anyone whose religious ritualistic performances do not raise him to renunciation, and anyone situated in renunciation that does not lead him to devotional service to the Supreme Personality of Godhead must be considered dead, although he is breathing. Beautiful shloka, line by line, normal tune of Bhagavad Gita. Neha yat karma dharmaya नेह यत् कर्म धर्माय न विरागाय कल्पते न विरागाय कल्पते न विरागाय कल्पते न विरागाय कल्पते न तीर्थपद सेवायै न तीर्थपद सेवायै जीवन्नपि मृतो हि सः जीवन्नपि मृतो हि सः जीवन्नपि मृतो हि सः जीवन्नपि मृतो हि सः नेह यत्कर्म धर्माय न विरागाय कल्पते नेह यत्कर्म धर्माय विरागाय कल्पते नेह यत्कर्म धर्माय न विरागाय कल्पते नेह यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपद सेवायै जीवन्नपि मृतो हि सः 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 नेह यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपद सेवायै जीवन्नपि मृतो हि सः नेह यत्कर्म धर्माय अविरागाय कल्पते न तीर्थपदसेवाय जीवन्नपि मृतो हि सः नेह यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपद सेवायै जीवन्नपि मृतो हि सः यत्कर्म धर्माय न विरागाय कल्पते तीर्थपद सेवायै जीवन्नपि मृतो हि सः। लिखा हुआ श्लोक एक बार पारायण मेरे से ध्यान से सुनना। श्रीमद् भागवतम 3.15.25 यच्च व्रदञ्च निमाशं वृषभानुवृत्त्या दूरे यमायुपरि न स्फुरणीय स्फुरणीयशीलाः वर्तुमित सुयशस कथनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः 3.15.43 तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गत स्वविवरेण चकार तेषां
संक्षोभमक्षरजुषाम् अपि चित्ततन्वोः. Chapter 23, 3.23.56. नेह यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो हि सः. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama Rama, Hare Hare.